प्रभातमित्राणि नमः संस्कृताय सम्प्रति वार्ताः श्रूयन्ताम्। विकसित भारत संकल्पाय दक्षिण राज्याणां त्वरा प्रगतिः निर्णायिका। नवदेहली प्रधानी श्री नरेंद्र मोदी शनिवासरे पुनश्च त्रिभ्यः वंदे भारत रैल्यानेभ्यः अमूर्त सहभागित्वेन चालनां प्रादात्। अस्मिन् समये भाषमाणः प्रधानी भारतीय रेलवे विभागः बहुभ्यः वर्षेभ्यः अनुभूताः समस्याः परिहर्तुं यशस्वी अभवत्। तथापि देशस्य प्रत्येकं प्रजायै उत्तम रेल प्रयाणस्य निश्चिततया प्रदानपर्यन्तं विश्रामं न स्वीकरोमि। 2017-2000 विकसित भारत संकल्पं स्प्रष्टुं दक्षिण भारतस्य राज्यानां त्वरागतेः प्रगतिरेव प्रमुखं निर्णायकं पात्रं निर्वहति। आयव्यय मंडने कर्णाटक तमिलनाडु प्रान्तयोः रैल योजनाभ्यः अधिकं धनं प्रदत्तम् इति उभयोः राज्ययोः रैल परिवहनम् उत्तम श्रेण्यां वर्तते इति अकथयत्। बेंगलुरु मधुरै मीरत लखनऊ चेन्नई नागरकोइल मध्ये वंदे भारतम रैल्यानानि संचारं करिष्यन्ति। प्रिय श्रोतारः, अग्रिम वार्तां वयं पुनः शृणुमः पश्यामश्च। अजित दोवलः भागम् अवहत् कोलंबो भारतदेशस्य प्रधानमन्त्रिणा भद्रता सूचनाकर्ता अजित दोवलः श्रीलङ्कादेशस्य कोलंबो नगरे समावेशे भागम् अवहत्। तत्र सः नैकेषाम् अभिलेखानाम् उपरि हस्ताङ्कनम् अकार्षीत्। भारत माल्डीव्स मारिश श्रीलङ्का देशानां मध्ये प्रादेशिक भद्रता सहयोगस्य दिशि हस्ताङ्कन कार्यक्रमः महत्वपूर्णं पदं ददाति। एतद्विषये 2023 डिसेम्बर मासे मारिशस् देशे सम्पन्नायां सभायाम् एव चर्चा कृता अवर्तत। अयं सह सम्बन्धः हिन्दू महासागर प्रदेशे भद्रता स्थिरतयोः पथ्यावहनानां सम्मुखीकरणे प्रमुखं पात्रं निर्वहति। हस्तांकन कार्यक्रमे दोवल वर्यः सांप्रदायिकानाम् असाम्प्रदायिकानां भद्रता पथ्यावहनानां परिहार विचारम् अकथयत्। प्रादेशिक सहकारस्य आवश्यकतामपि दोवलः व्यवृणोत्। कार्यक्रमात् प्राक् दोवल वर्यः श्रीलङ्कादेशस्य अध्यक्षेण रानिल विक्रम सिंहे वर्येण प्रधानिना दिनेश गुणवर्धनेन माल्डीव्स देशस्य इब्राहिम लतीफ वर्येण च इतरैः गणैश्च सह वार्तालापम् अकरोत्। एवमेव अन्यैः राजतान्त्रिक अधिकारिभिः सह संवादमपि अकरोत्। श्रोतारः, नूतन वार्तां पुनः वयं शृणुमः। विमानयानम् आरब्धं। नेपाल देशस्य जोन्सन नगरात् पोखरा पर्यन्तं विमानयानं पुनः आरब्धम् अस्ति। प्रतिकूल वातावरण कारणेन जून मासस्य 29 दिनाङ्के विमानयानं स्थगितम् अवर्तत। पोखरा नगरी तु नेपाल देशस्य प्रवासोद्यम राजधानी वर्तते। एवमेव जोन्सन नगरम् अपि रमणीय प्रदेशे युक्तमस्ति। विमानयानद्वारा अनयोः नगरयोः मध्ये केवल 20 निमेषैः प्रयातुं शक्यते। मार्गेण गम्यते चेत् 6 घण्टापर्यन्तं समयः स्वीक्रियते। सर्वदा वर्षाकाले भूपतनेन मार्गाः अवरुद्धाः भूत्वा प्रवासोद्यमः अधपतति। अतः आर्थिकता दौष्ट्यम् आवहति। अधुना विमानयानस्य पुनः आरम्भणेन विदेशी प्रवासिनाम् आगमनाय आनुकूल्यं भवति। तद्वारा आर्थिकता वर्धते इति आशंसन्ति अधिकारिणः। प्रतिवत्सरमपि वर्षाकाले मासद्वयपर्यन्तं विमानयानम् अपि स्थग्यते। एभिः विमानैः मुक्तिनाथ विष्णुदेवालयं गन्तारः भारतीयाः प्रवासिनः अधिकतया भवन्ति। श्रोतारः, अग्रिमवार्तां वयं पुनः शृणुमः।
मुस्लिम विवाह विच्छेदनयोः पञ्जीकरणं गुवाहाटी अहिंसा प्रान्तस्य मुख्य मंत्री हेमंत बिश्व शर्मा पूर्वं यथा सूचयत् तथा इदानीम् अस्सां राज्यस्य भाजपक्षस्य सर्वकारः मुस्लिम विवाह विच्छेदनयोः पूर्वतनं नियमं निष्कास्य मुस्लिम विवाह विच्छेदनयोः पञ्जीकरणं सर्वकारे एव कार्यम् इति नूतनं विधेयकम् अवम् अन्वमन्यत एतेन एकरूपनागरिकसंहितायाः कार्यान्वयनस्य दिशि पदं न्यदधात् असम राज्य मुस्लिम विवाह विच्छेदनाभ्यां नवदशशत पञ्चत्रिंशत् इति तमवर्षस्य नियमः पाल्यमानोऽस्ति एतन्नियमानुसारं मुस्लिम समुदाये बाल्य विवाहं कर्तुम् अवकाशः लभ्यमानः आसीत् सर्वकारस्य स्थाने मुस्लिम काजी पञ्जीकरणं करोति स्म इतः परमेवं न भविष्यति काजिस्थाने सर्वकारीय व्यवस्थायां पञ्जीकरणार्थं नूतनं विधेयकं समन्वयति मुस्लिम जनाः इतः परं विवाह विच्छेदनं प्राप्तुम् अन्यमतीया इव न्यायालयं शरणं गच्छेयुः एतस्मात् नूतन विधेयकात् मुस्लिम महिलाः दृढाः भविष्यन्ति स्वजीवने प्रिय श्रोतारः बन्धवश्च अग्रे नूतन वार्तां पठामः शिरसा प्रणम्य क्षमां याचे पालघर सिन्धुदुर्गस्य दुर्गे प्रतिष्ठापितस्य छत्रपति शिवाजी महाराजस्य प्रतिमा अपतत् इति महाराष्ट्र प्रान्तस्य राजकार्य विवादस्य झञ्झावातम् उदपादयत् एतद्विषये प्रधानी श्री नरेन्द्र मोदी स्वमौनं त्यक्त्वा क्षमाम् अयाचत छत्रपति शिवाजी महाराज इति केवलं न नामधेयम् अस्माकं स देवः अहमद्य तस्य पादौ शिरसा स्पर्शं कृत्वा क्षमां प्रार्थये इति प्रधानी अकथयत् श्रोतारः अग्रिमवार्तां पुनः वयं पठामः शृण्वन्तु महिला नक्सल त्रयस्य हत्या नारायणपुरे भद्रता दलेन कृते कार्याचरणे तीसरो नक्सल महिला हता इति घटना गुरुवासरे प्राचलत् नारायणपुर कंकेर मंडलयोः सीम्ने नक्सलाः सुगुप्ताः वर्तन्ते इति वृत्तम् आधृत्य विशेष कार्यदलं मण्डलारक्षितदलं सीमाभद्रतादलं च मिलित्वा कार्याचरणम् अकुर्वन् तदा अभूद्मात् अरण्यप्रदेशे प्रातः नक्सलैः सह संघर्षः सञ्जातः तदा तीस्रः महिला नक्सलाः मारिताः एक वर्षावधौ छत्तीसगढ़ प्रान्ते 247 नक्सलाः भद्रता दलेन हताः श्रोतारः अग्रे सरामः वयं नूतनवार्तां पुनः पठामः पाकिस्तान व्यवहारः समाप्ताध्यायः नवदेहली पाकिस्तानेन सह अनिर्बन्धित व्यवहारः समाप्तो अध्यायः भयोत्पादना सम्भाषणं च मिलित्वा न प्रचलति एव इति विदेशांग सचिव जयशंकरो पुनश्च पाकिस्तान देशाय तीक्ष्णं सन्देशं प्रायशे अक्टोबर मासे पाकिस्ताने प्राचल्यमानायै सांघे सहकार शृङ्गसभायै आगन्तुं प्रधानिना नरेन्द्र मोदी पाकिस्तानम् आह्वानं प्रादात् एतदनुक्षणं विदेशांग व्यवहार सचिवः पाकिस्तानेन सह व्यवहारः समाप्तो अध्याय इति प्रतिक्रियां प्रादात् प्रतिभा पुरस्कारः बेंगलुरु अखिल कर्नाटक राज्य प्रौढ़शाला संस्कृताध्यापक संघ अखिल कर्नाटक राज्य प्रौढ़शाला संस्कृताध्यापक संघ 16 वर्षेभ्यः राज्यस्तरे 10वी कक्षायां प्रथम भाषा संस्कृतं तथा तृतीय भाषा संस्कृत छात्रान् 100% अंकान् स्वीकृतवतो प्रोत्साहयन् वर्तते अस्मिन् वर्षे प्रतिभा पुरस्कार कार्यक्रमः बेंगलुरु नगरे आगस्ट मासस्य 18 तथा 25 दिनाङ्कयोः समाजायत एकैक कार्यक्रमे 200 छात्राः पुरस्कारं स्वीकृतवन्तः संस्कृताध्यापक संघेन गत 16 वर्षेभ्यः प्रतिभा पुरस्कार कार्यक्रमः आचर्यमाणोऽस्ति 16 वर्षाचरण संदर्भे कर्नाटक आद्यन्ते 16 मंडलेषु प्रतिभा पुरस्कार कार्यक्रमाः समायोजिताः आसन् एकस्मिन्नेव दिने 2-3 कार्यक्रमान् विविध प्रदेशेषु आयोजितवन्तः आसन् अध्यक्ष विद्वान् नारायण भट्टवर्यः सर्वैः संघस्य अभिवृद्ध्ये अपारं परिश्रमः क्रियमाणोऽस्ति संघस्य निर्देशकः श्री हरि नारायण मय्यः श्री कृष्ण वि भट्ट श्रीमती मुकाम्बिका हेगड़े राज्यस्तरीय कोषाधिकारिणे तत्तत् मंडलाध्यक्षाः सदस्याः सर्वे
संघस्य अभिवृद्धे तथा संस्कृत भाषा प्रचाराय प्रसाराय च कार्यक्रमान् आयोजयन्तः सन्ति। प्रिय श्रोतारः बन्धवश्च अद्यतनीयाः सर्वाः वार्तात्रयः समाप्यन्ते। मिलामः पुनः भिन्नवार्ताभिः सह वयं श्वः। तावत् मंगलम भवतु। जयतु संस्कृतम जयतु भारत। साथियों, यदि आप पहली बार इस चैनल को देख रहे होंगे तो सब्सक्राइब करेंगे, बेल आइकॉन बटन को ऑन करेंगे और प्रतिदिन आप यूं संस्कृत समाचार सुनते रहेंगे।